हरे कृष्ण श्रीमन्नारायणीयं दशकं 92 वेदैः सर्वाणि कर्माणि अफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीशा मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाक्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगः तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैरपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदधदै विभो त्वत्प्रसादं भजेयं स्त्रीशूद्राः त्वत्कथादिश्रवणविरहिताः आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विषकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृथा मां पापोऽयं कृष्णरामेत्यभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्रात्रा मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिं तादृशं मा कृथा मां श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्सुवाद्यङ्कितमरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैः विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैरिह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलदनचिरात् त्वत्प्रसादं भजन्ते जाताश्रेता कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषयविषरसैर्मा विभो वञ्चयास्मान् भक्तास्तावत् कलौ स्युः द्रमिलभुवि ततो भूरिशस्तत्र चोच्चैः कावेरीं ताम्रपर्णीमनु किल कृतमालाञ्च पुण्यां प्रतीचीं मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्रसं त्वय्याशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवां दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित्परीक्षित् हन्तुं व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात् त्वत्सेवाद्याशु सिद्धयेत् असदिह न तथा त्वत्परे चैष भीरुः यत्तो प्रागेव रोगादिभिरपहरते तत्र शिक्षयैनं गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यष्टाप्ययत्नान्यपि कलिसमये त्वत्प्रसादप्रवृद्धया क्षिप्रं मुक्तिप्रदानेत् अभिददऋषयः तेषु मां सज्जयेथाः देवर्षीणां पितॄणामपि च न पुनर्ऋणी किङ्करो वास भूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलम् अपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोत्थतापान् पवनपुरपते रुन्धि
भक्तिं प्रणीयाः। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।